श्रीगणेशपञ्चरत्नस्तोत्रम् मुदाकरत्तमोदकं सदा विमुक्तिसाधकं कलादरावतंसकं विलासिलोकरक्षकम् हनायकैकनायकं विनाशिते बदैत्यकं न नमामि तं विनायकम् न तेतरातिभीकरं न वोदितर्कभास्वरं न मत्सुरारिनिर्जरं न सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् किञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणम् प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तमन्तकान्तकात्मजं अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं रुदन्तरे निरन्तरं वसन्तमेव योगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् हरोगतामदोषतां सुसाहितीं सुपुत्रं समाहितायुरष्टभूतिमभ्युपैति सोचिरात् इति श्रीशङ्करभगवतः कृतौ श्रीगणेशपञ्चरत्नस्तोत्रं सम्पूर्णम् श्रीगणाधिपपञ्चरत्नं श्रीशृङ्गेरीजगद्गुरुश्रीसच्चिदानन्दशिवाभिनवनृसिंहभारतीमहास्वामिविरचितम् सरागलोकदुर्लभं विरागिलोकपूजितं सुरासुरैर्नमस्कृतं जरापमृत्युनाशकम् गुरुं श्रिया हरिं जयन्ति यत्पदार्चकन्नमामितं कृपापयप्पयो निदिम् गिरीन्द्रजामुकाम्बुजप्रमोददानभास्करं करीन्द्रवक्त्रमानतागसङ्गवारणोद्यतं सरिसृपेशबद्धकुक्षिमाश्रयामि सन्ततं शरीरकान्तिनिर्जिताब्जबन्धुबालसन्ततिम् शुकादिमौनिवन्दितं गकारवाच्यमक्षरं प्रकाममिष्टदायिनं सकामनं चकासतं चतुर्भुजैर्विकासि पद्मपूजितं प्रकाशितात्मतत्त्वकं नमाम्यहं गणाधिपम् नराधिपत्वदायिकं स्वरादिलोकनायकं ज्वरादिरोगवारकं निराकृतासुरव्रजं कराम्बुजोल्लसात्रुणिं विकारशून्यमानसैरुदा सदा विभावितं मुदा नमामि विघ्नपम् श्रमापनोदनक्षमं समाहितान्तरात्मनां सुमादिभिं सदार्चितं क्षमानिधिं गणाधिपं रमादवादिपूजितं यमान्तकात्मसम्भवं शमादिषड्गुणप्रदं नमाम्यहं विभूतये गणाधिपस्य पञ्चकं ऋणामभीष्टदायकं प्रणामपूर्वकं जना पठन्ति ये मुदायुताः भवन्ति ते विदाम्पुरं प्रगीत वैभवाजवात् चिरायुषोधिकश्रिय सुसुनवो न संशयः इति श्रीगणाधिपपञ्चरत्नं सम्पूर्णम् षडाननं चन्दनलेपिताङ्गं महोरसम् दिव्यमयूरवाहनम् रुद्रस्य सूनं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारातटमन्दिरस्थम् कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयीतनुं शूलमसी ददानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये सुरारिघोराः वशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये इष्टार्थसिद्धिप्रदमीशपुत्रं मिष्टान्नदम्भूसुरकामधेनुं गङ्गोद्भवं सर्वजनानुकूलं ब्रह्मण्यदैवं शरणं प्रपद्ये या श्लोकपञ्चमिदं पठति ह भक्त्या ब्रह्मण्यदेवा विनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यदिष्टमन्ते स गच्छति मुदा गुहसाम्यमेव